శ్రీవేంకటాచలాధీశం శ్రియాధ్యాసితవక్షసం శ్రితచేతనమందారం శ్రీనివాసమహం భజే. అపౌరుషేయములైనటువంటి వేదములు అనాది సిద్ధములు. శ్రౌత యాగ క్రతువులు ఆచరించడం చేత అవి అమరత్వాన్ని త్రివిష్టప పదాన్ని అనుగ్రహిస్తూ ఉన్నాయి. చతుర్థకాండలో మహాగ్నిచయన ప్రకరణం గురించి విస్తీర్ణంగా వివరించబడింది. అందులో వసోర్ధారేతి మంత్రములు అన్న సమృద్ధితో పాటు నిత్యధనాగమాన్ని అందిస్తూ ఉన్నాయి. నిత్యధనాగమం అంటే కర్మఫలం సంతతిగా లభించుట. చేసినటువంటి సుకృతములు మనకి ఫలవంతమవ్వాలి కనుక అటువంటి ఫలాన్ని వేదములు అనుగ్రహిస్తూ ఉన్నాయి. మమాగ్నే అనువాకంలో మయ్య దేవా ద్రవిణమాయ జంతాం మయ్యాశీరస్తు అని ఉన్నది. ద్రవిణం ఆయజంతాం. ద్రవిణం అంటే ధనము, సంపద, ఐశ్వర్యము. ఇవి ఆయజంతాం అనగా సర్వతః సంపాదయంతు. ఎప్పుడు కూడా అన్ని ప్రక్కల నుండి ధనము లభించుగాక, ఐశ్వర్యము పొందెదముగాక. ఏ విధంగా అంటే సంతతము, ఎప్పుడు కూడా దానికి వ్యవధి అనేది లేకుండా నిత్యము కూడా ధనాగం జరగాలి అని ఇక్కడ యజమాని కోరుకుంటున్నాడు. మయి నాయందు నాకు అని. అలాగే ఆశీరస్తు అని, మయి ఆశీరస్తు, నాకు ఆశీస్సులు కావాలి అంటే ఎటువంటి ఆశీస్సులు అంటే ఆశాస్యమానం ఫలం. ఆశీహి అంటే ఆశీరస్తు అంటే ఆశాస్యమానం ఫలం. కోరదగినటువంటి మనోరథాలు సిద్ధించాలి. మయి సిద్ధిర్భవతు కనుక నాకు సిద్ధించాలి అని కోరుకుంటూ ఉన్నాడు. కనుక ఇటువంటి కోరికలన్నీ కూడా సిద్ధించాలి అంటే మంత్రశక్తి కావాలి, మంత్ర బలం కావాలి. ఆ మంత్రాదుల ద్వారానే ఆ స్వామికి కైంకర్యములు జరిగి ఆ మంత్రమూర్తి అయినటువంటి, మంత్ర ప్రమాణం మూర్తి అయినటువంటి, మంత్రైక వేద్యమైనటువంటి, మంత్రస్వరూపమైనటువంటి ఆ మంగళమూర్తి వెంకటేశ్వర స్వామి దివ్య అనుగ్రహం చేత ఈ యొక్క పారాయణ ద్వారా సమస్త భక్తులకు కూడా సర్వాభీష్ట సిద్ధి కలగాలి అని ఈరోజు పారాయణాన్ని ప్రార్థన ప్రారంభం చేసుకుంటూ ఉన్నాం. శ్రీ గురుభ్యో నమః. హరి ఓం. ఏకాచమే మే తిస్రః తిస్రశ్చ చమే మే పంచ పంచ చమే మే సప్త సప్త చమే మే నవ నవ చమే మా ఏకాదశ ఏకాదశ చమే మే త్రయోదశ త్రయోదశ త్రయోదశేతి త్రయః దశ చమే మే పంచదశ పంచదశ పంచదశేతి పంచదశ చమే మే సప్తదశ సప్తదశ సప్తదశేతి సప్తదశ చమే మే నవదశ నవదశ నవదశేతి నవదశ చమే ఏకవింశతిః ఏకవింశతిశ్చ ఏకవింశతిరిత్యేకా వింశతిః చమే మే త్రయోవింశతిః त्रयोविंशतिश्च
त्रयोविंशतिरिति त्रयः विंशतिः च मे पञ्चविंशतिः पञ्चविंशतिश्च पञ्चविंशतिरिति पञ्चविंशतिः च मे सप्तविंशतिः सप्तविंशतिश्च सप्तविंशतिरिति सप्तविंशतिः च मे नवविंशतिः नवविंशतिश्च नवविंशतिरिति नवविंशतिः च मे एकत्रिंशत् एकत्रिंशच्च एकत्रिंशदित्येकत्रिंशत् च मे त्रयस्त्रिंशत् त्रयस्त्रिंशच्च त्रयस्त्रिंशदिति त्रयः त्रिंशत् च मे चतस्रः चतस्रश्च च मे अष्टौ च मे द्वादश द्वादश च मे षोडश षोडश च मे विंशतिः विंशतिश्च च मे चतुर्विंशतिः चतुर्विंशतिश्च चतुर्विंशतिरिति चतुर्विंशतिः च मे अष्टाविंशतिः अष्टाविंशतिश्च अष्टाविंशतिरित्यष्टाविंशतिः च मे द्वात्रिंशत् द्वात्रिंशच्च च मे षट्त्रिंशत् षट्त्रिंशच्च षट्त्रिंशदिति षट्त्रिंशत् च मे चत्वारिंशत् चत्वारिंशच्च च मे चतुश्चत्वारिंशत् चतुश्चत्वारिंशच्च चतुश्चत्वारिंशदिति चतुश्चत्वारिंशत् च मे अष्टाचत्वारिंशत् अष्टाचत्वारिंशच्च अष्टाचत्वारिंशदित्यष्टाचत्वारिंशत् च मे वाजः वाजश्च च प्रसवः प्रसवश्च प्रसव इति प्रसवः अभिजः अभिजश्च अभिज इत्यभिजः च क्रतुः क्रतुश्च च शुभः शुभश्च च मूर्धा मूर्धा च व्यष्णियः व्यष्णियश्च व्यष्णिय इति अश्नियः चान्द्यायनः आन्द्यायनश्च चान्द्यः अन्त्यश्च च भुवनः भुवनश्च च भुवनः भुवनश्च चाधिपतिः अधिपतिश्च अधिपतिरित्यधिपतिः वाजोनः न सप्त सप्त प्रदिशः प्रदिशश्चतस्रः प्रदिश इति प्रदिशः चतस्रो वा परावतः परावत इति परावतः वाजोनः नो विश्वैः विश्वैर्देवैः देवैर्धनसातौ धनसाताविह धनसाताविति धनसातौ इहावतो अवद्वित्यवतो विश्वे अद्य मरुतः मरुतो विश्वे विश्व ऊती ऊती विश्वे विश्वे भवन्तु भवन्त्वग्नयः अग्नयः समिद्धाः समिद्धा इति समिद्धाः विश्वेनः नो देवाः देवा अवसा अवसा आगमन्तु भवन्तु विश्वम् विश्वमस्तु
अस्तु द्रविणम् द्रविणम् वाजः वाजो अस्मे अस्मे इत्यस्मे वाजस्य प्रसवम् प्रसवम् देवाः प्रसवमिति प्रसवम् देवारथैः रथैर्याता याता हिरण्ययैः हिरण्ययैरिति हिरण्ययैः अग्निरिन्द्रः इन्द्रो बृहस्पतिः बृहस्पतिर्मरुतः मरुतः सोमपीतये सोमपीतय इति सोमपीतये वाजे वाजेवता वाजे वाज इति वाजे वाजे अवत वाजिनः वाजिनो नः नो धनेषु धनेषु विप्राः विप्राः अमृताः अमृताऋतज्ञाः ऋतज्ञा इत्युऋतज्ञाः अस्य मध्वः मध्वः पिबत पिबत मादयध्वम् मादयध्वम् तृप्ताः तृप्ता याता यात पथिभिः पथिभिर्देवयानैः पथिभिरिति पथिभिः देवयानैरिति देवयानैः वाजः पुरस्तात् पुरस्तादुता उत मध्यतः मध्यतो नः नो वाजः वाजो देवान् देवान् ऋतुभिः ऋतुभिः कल्पयाति ऋतुभिरित्यऋतुभिः कल्पयाति कल्पयाति वाजस्य हि प्रसवः प्रसवो नन्नमीति प्रसव इति प्रसवः नन्नमीति विश्वाः विश्वा आशाः आशा वाजपतिः वाजपतिर्भवेयम् वाजपतिरिति वाजपतिः भवेयमिति भवेयम् पयः पृथिव्याम् पृथिव्याम् पयः पयमोषधीषु ओषधीषु पयः पयो दिवि दिव्यन्तरिक्षे अन्तरिक्षे पयः पयो धाम् धामिति धाम् पयस्पतिः प्रदिशः प्रदिशः सन्तु प्रदिश इति प्रादिशः सन्तु मह्यम् मह्यमिति मह्यम् सम्मा मा सृजामि सृजामि पयसा पयसा घृतेन घृतेन सम्मा मा सृजामि सृजाम्यपः अप ओषधीभिः ओषधीभिरित्योषधीभिः सोऽहम् अहम् वाजम् वाजगो सनेयम् सनेयमग्ने अग्न इत्यग्ने नमकोषा सा समनसा समनसा विरूपे समनसेति सा मनसा विरूपे धापयेते विरूपे इति विरूपे धापयेते शिशुम् धापयेते इति धापयेते शिशुमेकम् एकगौ समीची समीची इति समीची द्यावा क्षमा क्षमा रुक्मः रुक्मो अन्तः अन्तर्वि विभाति भाति देवाः देवा अग्निम् अग्निम् धारयन् धारयन् द्रविणोदाः द्रविणोदा इति द्रविणः दाः स्वपर्णोऽसि असि नभस्वान् नभस्वार्द्रदारुः आर्द्रदारुः शम्भुः आर्द्रदारुरित्यार्द्रदारुः शम्भोर्मयो भोः शम्भोरिति शम्भोः मयो भोरभि मयो भोरिति मयः भोः अभिमा वाहि वाहि स्वाहा स्वाहा मारुतः मारुतोऽसि असि मरुताम्
मरुताङ्गणः गणः शम्भोः शम्भोर्मयो भोः शम्भोरिति शम्भोः मयो भोरभि मयो भोरिति मयः भोः अभिमा मा वाहि वाहि स्वाहा वस्युः अवस्युरसि असि दुवस्वान् दुवस्वान् शम्भोः शम्भोर्मयो भोः शम्भोरिति शम्भोः मयो भोरभि मयो भोरिति मयः भोः अभिमा मा वाहि वाहि स्वाहा स्वाहेति स्वाहा अग्नियुलक्ष्मी युलक्ष्मी शवसा शवसा घृतेन घृतेन दिव्यम् दिव्यगो सुवर्णम् सुपर्णम् वयसा सुपर्णमिति सुपर्णम् वयसा बृहन्तम् बृहन्तमिति बृहन्तम् तेन वयम् वयम् पदेम पदेम ब्रध्नस्य ब्रध्नस्य विष्टपम् विष्टपकुम् सुवः सुवो रुहाणाः रुहाणा अधिनाके नाग उत्तमे उत्तम इत्युत्तमे इमौ ते पक्षौ पक्षावजरौ अजरौ पदत्रिणः पदत्रिणो याभ्यागो रक्षागुंसि रक्षागस्य अपहगोऽसि अपहगस्य अग्ने अपहगोऽसीत्यपहगोऽसि अग्नित्यग्ने ताभ्याम् पदेम पदेम सुकृताम् सुकृतामो सुकृतामिति सुकृताम् लोकम् लोकम् यत्र यत्र ऋषयः प्रथमजाः प्रथमजाये प्रथमजा इति प्रथमजाः ये पुराणाः पुराणा इति पुराणाः छिदसि असि समुद्रयोनिः समुद्रयोनिरिन्दुः समुद्रयोनिरिति समुद्रयोनिः इन्दुर्दक्षः दक्षस्येनः श्येन ऋतावा ऋतावेद्यृतावा हिरण्यपक्षस्य गुणः हिरण्यपक्ष इति हिरण्यपक्षः शकुनो भुरण्यः भुरण्युर्महान् महान् सधस्थे सधस्थे ध्रुवः सधस्थ इति सधास्थे ध्रुवः निषत्तः निषत्त इति निषत्तः नमस्ते ते अस्तु अस्तु मा हिगुंसेर्विश्वस्य विश्वस्य मूर्धन्नधि अधितिष्ठसि तिष्ठसि श्रितः श्रित इति श्रितः समुद्रे ते हृदयम् हृदयमन्तः अन्तरायुः आयुर्द्यावा पृथिवी भुवनेषु द्यावा पृथिवी इति द्यावा पृथिवी भुवनेष्वर्पिते अर्पिते इत्यर्पिते उद्नो दत्ता दत्तो दधिम् अदधिम् भिन्द उदधिमित्युदाधिम् भिन्द दिवः दिवः पर्जन्यात् पर्जन्यादन्तरिक्षात् अन्तरिक्षात् पृथिव्यास्ततः ततो नः नो वृष्ट्यावता अवतेत्यवता दिवो मूर्धासि असि पृथिव्या नाभिरोर्गपाम् ओषधीनामित्योषधीनाम् विश्वायुः शर्मा
विश्वायुरिति विश्वा आयुः शर्म सप्रथाः सप्रथा नमः सप्रथा इति सा प्रथाः नमस्पथे पथ इति पथे येन ऋषयः ऋषयस्तपसा तपसा सत्रम् सत्रमासते आसते धानाः इन्धाना अग्निम् अग्निगुं सुवः सुवराभरन्तः आभरन्त इत्याभरन्तः तस्मिन्नहम् अहम् नाके अग्निम् अग्निमेतम् एतय्यम् यमाहुः आहुर्मनवः मनवस्तीर्णबर्हिषम् स्तीर्णबर्हिषमिति स्तीर्णबर्हिषम् सम्पत्नीभिः पत्नीभिरनु अनुगच्छेम गच्छेम देवाः देवाः पुत्रैः पुत्रैर्भ्रातृभिः भ्रातृभिरुत भ्रातृभिरिति भ्रातृभिः उत वा हिरण्यैः हिरण्यैरिति हिरण्यैः नाकम् गृह्णानाः गृह्णानाः सुकृतस्य सुकृतस्य लोके सुकृतस्येति सुकृतस्य लोके तृतीये तृतीये पृष्ठे पृष्ठे अधिरोचने रोचने दिवः दिव इति दिवः आवाचः वाचो मध्यम् मध्यमरुहत् अर्हद्भुरण्युः भुरण्युरयम् अयमग्निः अग्निः सत्पतिः सत्पतिश्चेकितानः सत्पतिरिति सतोपतिः चेकितान इति चेकितानः पृष्ठे पृथिव्याः पृथिव्या निहितः निहितो दविद्युदत् निहित इति निहितः दविद्युदधस्पदम् अधस्पदम् कृणुते अधस्पदमित्यधः पदम् कृणुते ये पृतन्यवः पृतन्यव इति पृतन्यवः अयमग्निः अग्निर्वीरतमः वीरतमो वयोधाः वीरतम इति वीरतमः वयोधा सहस्रियः वयोधा इति वयः धाः सहस्रियो दीप्यताम् दीप्यतामप्रयुच्छन् अप्रयुच्छन्नित्यप्रयुच्छन् विभ्राजमानः शरीरस्य विभ्राजमान इति विभ्राजमानः शरीरस्य मध्ये मध्य प्रयाता यात दिव्यानि दिव्यानि धाम धामेति धाम प्रच्यवद्भम् च्यवद्भमनु अनुसम् प्रयाता याताग्ने अग्ने पथः पथो देवयानान् देवयानान् कृणुध्वम् देवयानानिति देवयानान् कृणुध्वमिति कृणुध्वम् अस्मिन् सधस्थे सधस्थे अधि सधस्थ इति सधास्थे अध्युत्तरस्मिन् उत्तरस्मिन् विश्वे उत्तरस्मिन्नित्युत्तरस्मिन् विश्वे देवाः देवा यजमानः यजमानश्च सीदत सीदतेति सीदता येन सहस्रम् सहस्रम् वहसि वहसि येनाग्ने अग्ने सर्ववेदसम् सर्ववेदसमिति सर्ववेदसम् ते देवम् इमं यज्ञम् यज्ञन्नः नो वः वः देवयानः देवयानो यः देवयान इति देवयानः योत्तमः उत्तम इत्युत्तम
बुध्यस्वाग्ने अग्ने प्रतिजागृहि जागृह्येनम् येन विष्टापूर्ते इष्टापूर्ते इष्टापूर्ते इति इष्टापूर्ते समो सृजेथामयम् अयम् च चेति च पुनः कृण्वग्रस्त्वा पितरम् युवानमन्वादागुंसि त्वयि अन्वादागुंसीरित्यनो आदागुंसि त्वयि तन्तुमेतम् एतमित्येतम् अयन्ते ते योनिः योनिर्ऋत्वियः ऋत्वियो यतः यतो जातः जातो अरोचथा इत्यरोचथाः तम् जानन्नग्ने अग्न आरोह अथानः नो वर्धया रयिमिति रयिम् ममाग्ने वर्चः वर्चो विहवेष्मस्तु विहवेष्विति विहवेषु अस्तु वयम् त्वा स्वेन्धानाः इन्धानास्तनुवम् पुषेमेति पुषेम मह्यम् नमन्ताम् प्रदिशश्चतस्रः प्रदिश इति प्रदिशः त्वयाध्यक्षेण पृतनाः अध्यक्षेणेत्यधि अक्षेण पृतना जयेमेति जयेम मम देवा विहवे सन्तु विहव इति विहवे सन्तु सर्व इन्द्रावन्तः मरुतः इन्द्रावन्त इतीन्द्रावन्तः मरुतो विष्णुरग्निः अग्निरित्यग्निः मम अन्तरिक्षमुरु गोपमस्तु अस्तु मह्यम् वातः पवताम् कामे अस्मिन्नित्यस्मिन् मयि देवा द्रविणमा आयजन्ताम् मय्याशीः आशीरस्तु आशीरित्याशीः अस्तु मयि देवहूतिरिति देवाहूतिः दैव्या होतारा वनिषन्त पूर्वेरिष्टाः अरिष्टाः श्याम तनुवा सुवीरा इति सुवीराः मह्यं यजन्तु मम यानि हव्यागोतिः आगोतिः सत्या आगोतिरित्यागोतिः सत्या मनसो मे अस्तु अस्मित्यस्तु ये धोमा मानि निगाम् कथमच्छनाहम् अहम् विश्वे देवासो अधिवोचता मे देवी षडुर्वीरिति षट् उर्वीः उरुणः न
कृणोत विश्वे विश्वे देवासः देवास इह वीरयध्वम् वीरयध्वमिति वीरयध्वम् महास्महि हास्महि प्रजया प्रजयामा प्रजयेति प्रार्थया मा तनूभिः तनूभिर्मा मारधामा प्रधामद्विषते द्विषते सोमा सोमराजन् राजन्निति राजन् अग्निर्मन्युम् मन्युम् प्रतिनुदन् प्रतिनुदन् पुरस्ताद् प्रतिनुदन्निति प्रतिनुदन् पुरस्ताददब्धः अदब्धो गोपाः गोपाः परि गोपा इति गोपाः परिपाहि पाहि नः न स्वम् त्वमिति त्वम् प्रत्यक्षो यन्तु यन्तु निगुतः निगुतः पुनः निगुत इति निगुतः पुनस्ते ते मा अमैहाम् येषाम् चित्तम् चित्तम् प्रबुधा प्रबुधावि प्रबुधेति प्राबुधा विनेशत् नेषदिति नेषत् धाता धातॄणाम् धातॄणाम् भुवनस्य भुवनस्य यः यस्पतिः Oh